येनाक्षरसमं ज्ञायते कृष्णं व्याकरणं प्रोक्तं तत्कारणं फलतोऽस्मिन् श्रोत्रादन्ते भवत्याः प्रार्थना तु न श्रूयते एव, किञ्चित् कापि समस्या अस्ति। अस्तु, आरम्भं कुर्मः। इदानीं वयं गतदिवसे एकक्षणम् आम्, गतदिवसे वयम् एतावत्पर्यन्तं दृष्टवन्तः। कुतः? चलनशब्दार्थात् अकर्मकात् युज् इति तावत्पर्यन्तं वयं दृष्टवन्तः। तत्र चलनार्थकधातुभ्यः अनन्तरं पुनः किमर्थं शब्दार्थकधातुभ्यः तदपि अकर्मकधातुभ्यः तत्र किं भवति इति तस्मात् युज् प्रत्ययः भवति इति अस्माकं विषयः आसीत्। एवम् अस्माकं विषयः आसीत्। तर्हि तदनन्तरं तत्र उदाहरणानि अपि वयं दृष्टवन्तः। चलनः, चोपनः, कम्पनः, शब्दनः, रवणः इत्यादि उदाहरणानि अपि वयं दृष्टवन्तः। अकर्मकात् किम् इति प्रश्नः पृष्टः। तस्य उत्तरम् अपि उक्तं। तत्र पठिता विद्याम् इति, पठिता विद्याम् इति तत्र तत्र तृच् भवति, तत्र तु एतत् न भवति, अयं विषयः न भवति इति अस्ति। तावत्पर्यन्तं वयं दृष्टवन्तः। तदनन्तरम् अग्रिमं सूत्रम् अनुदात्तयितश्च हलादेः इति अग्रिमं सूत्रम्। अनुदात्तयितश्च हलादेः इति तत्र सूत्रं, सूत्रसङ्ख्या अस्ति 3129। अनुदात्तेतश्च हलादेः इति अग्रिमं सूत्रम्। तत्र एवमस्ति, अनुदात्तेतः च हलादेः इति अस्ति। अनुदात्तेतः इत्युक्ते अनुदात्त इत्त यस्य सः इति अनुदात्तेत् इति अस्ति तस्य विग्रहवाक्यम्। अनुदात्त इत्त यस्य सः इति अनुदात्तेत्, तस्मात् अनुदात्तेतः इति अस्ति। हल आदिः, एवं हल आदिः हलादि इति, हल आदिः यस्य सः इति हलादिः, हल आदिः यस्य सः हलादिः। तदनन्तरं पुनः किमस्ति तत्र अन्यः शब्दः अनुदात्तेतः, अनन्तरम् अनुदात्तेतः च हलादेः इति अस्ति। अकर्मकात् इति अनुवर्तते पूर्वसूत्रात् चलनशब्दार्थः अकर्मकात् युच् इति सूत्रात् अकर्मकात् इति अनुवर्तते। तदनन्तरं पुनः अन्यः कः शब्दः युच् इति पूर्वसूत्रात् युच् इत्यपि तत्र अनुवर्तते, कृदति प्रत्ययः परश्च, तदनन्तरम् अनुदात्तश्च, अनन्तरं धातोः, अनन्तरं वर्तमाने आक्वेतच्छीलतद्धर्मसत्साधुकारिषु तद्भवन्तः जानन्ति तावत्पर्यन्तं किप्रत्ययविधायकसूत्रपर्यन्तम् अधिकारः तच्छील। इदानीं ये प्रत्ययाः विहिताः सन्ति ते सर्वे प्रत्ययाः तत्र कस्मिन् अर्थे भवन्ति? तच्छील, तद्धर्म, तत्साधुकारिषु कर्तरि भवति। तर्हि तत्र पुनः तत्र किमस्ति वक्तव्यम्? अनुदात्त इत् यो धातुः हलादिः अकर्मकः ततश्च युच् प्रत्ययः भवति इति अस्ति। तत्र आत्मनेपदलक्षणमस्ति अनुदात्त इत् इति। अनुदात्त इत् भवति, तर्हि अनुदात्त इत् भवति चेत् आत्मनेपदधातवः। अनुदात्त इत् यः धातुः तदपि पुनः कीदृशः? हलादि भवेत्। तस्य धातोः प्रथमवर्णः हल् वर्णः भवति, हलादिः भवति। अनन्तरम् अकर्मकधातुः भवति।
तादृशधातुभ्यः अपवादप्रत्ययः युच् प्रत्ययः भवति इत्यर्थः। अयम् अपवादप्रत्ययः किं भवति धातोः निमित्तं किं किं स्यात् तत्र युच् प्रत्ययस्य कृते प्रथमं तु एतद् भवति अनुदात्त इत् इति भवति, अनन्तरं हलादि धातुः भवति, तदनन्तरं पुनः ततः पुनः अकर्मक धातु इत्युक्ते किं किं भवेत् अकर्मक अनुदात्त इत् हलादि धातु भवति चेत् तच्छील तद्धर्म तत्साधुकारिषु अर्थेषु तत्र किं भवति युच् प्रत्ययः भवति इत्यर्थः। युच् प्रत्ययः विधीयते। तस्मात् युच् प्रत्ययस्य वयं जानीमः। युच् प्रत्ययः भवति चेत् तत्र किं भवति तत्र युवोरनाकौ इति सूत्रेण अन इति आदेशः भवति, अनादेशः भवति इति अस्ति। तर्हि अनुदात्त इत् हलादि अकर्मक धातोः युच् प्रत्ययः भवति इत्यर्थः। उदाहरणाय वर्तनः वर्धनः इत्यादि उदाहरणद्वयं तत्र दत्तमस्ति। अत्र शेषार्थः दत्तः अस्ति, अर्थात् अनुदात्त इदश्च हलादेः अकर्मकाद् युच् स्यात् इति कौमुदी सिद्धान्तकौमुद्याम् अकर्मकाद् युच् स्यात् इति उक्तम्। अवशिष्टं सूत्रादेव स्वीकरणीयं। तत्र अनुदात्त इदश्च हलादेः अकर्मकाद् युच् स्यात् इति तत्र सूत्रात् स्वीकरणीयं भवति इति एवं वृत्तिः अस्ति। तर्हि अत्र उदाहरणद्वयं वर्तनः वर्धनः इति अस्ति। तत्र वर्तनः इति प्रथमम् उदाहरणं। वर्तनः इति धातु कथं भवति वृत्तुवर्तने इति धातोः इति अस्ति। वर्तते इति वयं जानीमः। वर्तते इति वृत्तुवर्तने इति धातु व्रतुवर्तने इति धातोः वर्तते वर्तते वर्तन्ते जानन्ति भवन्तः, केवलम् एतत् परिचयार्थं दर्शितवान्। तत्र किं भवति वर्तनम् इति व्रतुधातोः तत्र किं भवति व्रत इति तिष्ठेत्, व्रत इति भवति। व्रत इति धातु, तस्मात् युच् प्रत्ययः, युच् प्रत्यये यु इति अवशिष्येत, तदनन्तरं व्रत इत्यस्य तत्र व्रत इति यु इत्यस्य स्थाने अन इति आदेशः, अन आदेशः व्रत अन इति तिष्ठति। व्रत अन इति स्थिते सति तत्र किं भवति पुगन्धलघुपथस्य इति गुणः भवति। गुणः भवति चेत् वर्त इति भवति, वर्त। मृगारस्य ऊरण्डपरः इति रपरत्वे वर्त अन इति भवति, तस्मात् वर्तन इति भवति। पुनः सुप्रत्यये पुनः ऋत्वे पुनः विसर्गे तत्र वर्तनः इति रूपं भवति, वर्तनः इति रूपं भवति। एवं प्रक्रिया अस्ति एतस्य वृत्त यु तदनन्तरम् अन आदेशः, एवं भवति प्रक्रिया। तत्र वर्धनः इत्यपि रूपमस्ति। वर्धनः इति रूपं तु एवमेवं भवति। वर्धनः इत्यत्र कः धातुः भवति? वर्धनः इत्यत्र वृद्धुवर्धने इति धातुः भवति, वृद्धुधातु। तदपि एकवारं दृष्ट्वा अग्रे गच्छामः। पश्यतु, वृद्धवृद्धौ वर्धने इति वर्धते वर्धेते वर्धन्ते इति अस्ति। तत्र वृद्धधातोः अपि एवमेवं रूपं भवति, वर्धनः इति। अर्थात् यस्य वर्धनं शीलमस्ति, सः यः स्वभावः अस्ति वर्धनं, सः वर्धनः इति तस्य एवं भवति। वृथ यु इति भवति, युच्च अनन्तरं वृथ अन आदेशः भवति, पुगन्धलघुपथस्य इति गुणः भवति। तर्हि वर्ध अन वर्धन इति शब्दः
सुप्रत्ययरुत्वे विसर्गे वर्धनः इति रूपं भवति। तत्र वर्धनः इति। तदनन्तरम् अग्रे तत्र दलप्रयोजनं वदति। दलप्रयोजनं प्रतिपादयति। अनुदात्त इतः इति किम् इति प्रश्नः। अनुदात्त इतः इति किम्? तर्हि तस्य उत्तरम् उक्तं किमस्ति? भविता इति प्रत्युदाहरणं दत्तं। तत्र पश्यतु, अनुदात्त इतः इति सूत्रे न भवति, केवलम् अकर्मक अनन्तरं हलाति इति वदति। तर्हि भूधातु हलाति अस्ति, अकर्मक अस्ति, तर्हि तस्मादपि युच् प्रत्ययः भवति। तस्मात् युच् प्रत्ययः अपेक्षितः नास्ति। तस्मात् सामान्य प्रत्ययः तृच् भवति। भूधातोः भविता भवितृशब्दः भवति, भविता भवितारो भविता। तर्हि तत्र अनिष्टरूपापत्ति भवति स्म। तस्मात् अनुदात्तेतः इति तादृशसन्दर्भः। केवल उदाहरणं भविता इति प्रत्युदाहरणम्। एवं तादृश अन्येषु अपि यत्र यत्र हलादि अस्ति, अकर्मक अस्ति, परन्तु अनुदात्त इत् नास्ति, तस्मात् युच् न भवेत्, तस्मात् युच् प्रत्ययः न भवेत् इति कृत्वा तत्र एवं नियमः। हलादेः इति किमर्थम् इति तत्र अकर्मक धातुः अस्ति, अनुदात्त इत् अस्ति, तर्हि हलादिरपि आवश्यकम्। अन्यथा पुनः किं भवति? एधिता इत्यादिषु किं भवति? तत्र युच् भवति। एधिता इति एध धातु, एध धातु अनुदात्त इत् अस्ति, हलादि नास्ति, अकर्मक अस्ति, एधते एथेते एथन्ते, तर्हि तत्रापि एवं युच् न स्यात्, युच् न भवेत् इति कृत्वा तत्रापि तत्रापि एवमेव अस्ति नियमः। अस्तु, अकर्मकात् इति किम्? इदानीं तृतीयम्। अनुदात्त इदपि अस्ति, हलादि अपि अस्ति, परन्तु अकर्मकं नास्ति, तर्हि ततः अपि युच् न स्यात्। तदर्थम् अकर्मकात् इति। वसिता वस्त्रम् इति अस्ति, वसिता वस्त्रम् इति तत्र उदाहरणं दत्तं। वस आच्छादने इति धातुः अस्ति। वस आच्छादने धातु सकर्मक धातुः अस्ति। सकर्मक धातुः अस्ति इति कृत्वा यदि अकर्मकात् इति प्रयोगः सूत्रे नास्ति, तर्हि सकर्मकेभ्यः धातुभ्यः अपि ये धातवः हलादि भवति, अनन्तरम् अनुदात्त इत् च भवन्ति, तेभ्यः अपि किं भवति स्म? तेभ्यः अपि युच् भवति स्म। तद् मा भवेत् इति कृत्वा व्यावृत्तिनिमित्तं सूत्रे किं दत्तम्? अकर्मकात् इति दत्तम्। इत्युक्ते सकर्मकधातुभ्यः न भवति। सकर्मकधातुभ्यः लक्षणम् अन्य सर्वम् अस्ति चेदपि, अनुदात्त इत् अस्ति, हलादि अस्ति, तथापि यदि अकर्मकधातुः नास्ति, सकर्मकः अस्ति, तर्हि तस्मात् अयं प्रत्ययः न भवेत्, न स्यात् इति व्यावृत्तिनिमित्तं सूत्रे अकर्मकात् इति शब्दः। एवम् अनुदात्तेतः हलादेः अकर्मकात् इति त्रयाणामपि दलप्रयोजनं प्रतिपाद्य वयम् अग्रे गच्छामः। अग्रिमं सूत्रं तत्र एवमस्ति सूत्रं। जु चङ्क्रम्य दन्द्रम्य सृ गृधि ज्वल शुच लश पत पतः इति सूत्रमस्ति। पश्यतु, जु चङ्क्रम्य दन्द्रम्य सृ गृधि ज्वल शुच लश पत पतः इति तत्र सूत्रं युच् विधायकं सूत्रं। युच् विधायकं सूत्रमस्ति। जुचङ्क्रम्य दन्द्रम्य सृगृधि ज्वल शुच लश पत पदः। जुचङ्क्रम्य दन्द्रम्य सृगृधि ज्वल शुच लश पत पदः इति सूत्रं। तत्र जु इति एकः सौत्रधातुः अस्ति। जु इति कुत्र नास्ति? धातुपाठे नास्ति। धातुपाठे जु इति धातुः नास्ति। तत्र तद् केवलं सौत्रधातुः अस्ति, अर्थात् सूत्रे दृश्यते, धातुपाठे नास्ति। जु धातु गतौ वेगे च। जु धातोः अर्थः गति, अनन्तरं पुनः वेगः। एतेषु अर्थेषु जु इति धातुः तत्र प्रयुज्यते। जवति इति वगैरे उदाहरणं भवितुमर्हति। तत्र अन्य चङ्क्रम्य दन्द्रम्य इति धातुद्वयं। चङ्क्रम्य दन्द्रम्य नामधातुः अस्ति, चङ्क्रम्य अनन्तरं दन्द्रम्य इति।
तत्र क्रमुपादविक्षेपे इत्यस्य नामधातुरूपमस्ति नामधातु अस्ति तत्र यङ् प्रत्ययः भवति यङ् प्रत्ययः भवति क्रमधातोः यङ् प्रत्ययः तस्मात् चङ्क्रम्य इति नामधातुः भवति वदामि अहं प्रक्रियां दर्शयामि दन्द्रम्य इति शब्दः अस्ति दन्द्रम्य इति नामधातुः अस्ति द्रमगतौ इति धातु द्रमगतौ इति धातोः यङ् प्रत्ययान्तः शब्दः नामधातुः अस्ति अन्ये धातवः सृ ग्रथ ज्वल शुच लश पत पद इति एते धातवः एतेभ्यः धातुभ्यः तर्हि जौ जू इति सौत्रधातु चङ्क्रम्य दन्द्रम्य इति नामधातु अन्ये सामान्यधातवः सृ गृध ज्वल शुच लश पत पतः एतेभ्यः पंचमी एकवचनमस्ति तत्र इतरेतरयोगद्वन्द्वः पंचमी एकवचनं तस्मात् किं भवति अनुवृत्तिः अस्ति युच् प्रत्ययः भवति कृत् प्रत्ययः कृत् इति संज्ञा भवति प्रत्ययः परश्च आद्युदात्तश्च धातोः वर्तमाने आक्वे तच्छील तद्धर्म तत्साधुकारिषु इति एतत् सर्वम् अनुवर्तते यथा पूर्वम् जुक् प्रभृतिभ्यः धातुभ्यः अत्र मुद्रणदोषः जुक् प्रभृतिभ्यः धातुभ्यः युच् प्रत्ययः भवति तच्छीलादिषु कर्तृषु इति सूत्रार्थः तच्छील तद्धर्म तत्साधुकारिषु अर्थेषु कर्तृषु किं भवति जुक् प्रभृतिभ्यः धातुभ्यः कः प्रत्ययः भवति युच् प्रत्ययः भवति इत्यर्थः युच् प्रत्ययः भवति अनुवर्तते युच् प्रत्यय विषयः तेन इदानीं तानि उदाहरणानि वयं पश्यामः प्रथमं जु इति धातुः अस्ति जु इति धातुः अस्ति जु धातोः कथं तत्र धातुपाठे तु नास्ति इति तत्र गन्तव्यं नास्ति जु गतौ वेगे च इत्यपि उक्तं तत्र किं भवति जु इति धातु अनन्तरं युच् प्रत्ययः अनन्तरं किं भवति जु इति तस्य अन इति आदेशः तदनन्तरं किं भवति तत्र अनादेशः उकारस्य सार्वधातुकार्थधातुकयोः इति गुणः तर्हि किं भवति जो इति भवति अन तदनन्तरम् अवादेशे जवन इति भवति तस्मात् सुप्रत्ययः ऋत्वे विसर्गे किं रूपं जवनः इति रूपं भवति सामान्यं सिम्पल् अस्ति किमपि नास्ति तत् जवनः इति जवनः इत्युक्ते यस्य वेगः अस्ति यः वेगेन चलति अथवा यस्य चलनस्वभावः अस्ति अथवा वेगस्वभावः अस्ति एतादृशः अस्ति जवनः इति जवनः इत्युच्यते तस्य तत्र किं रूपमस्ति चङ्क्रम्य इति अस्ति चङ्क्रम्य इति अग्रिमम् एतदस्ति नामधातुः अस्ति मूलधातुः अस्ति मूलधातुः किं भवति क्रमधातुः अस्ति क्रमधातु क्रमपादविक्षेपे इति अस्ति क्रमपादविक्षेपे इति धातु पश्यतु परस्मैपदी भुवादिगणे अस्ति क्रामति इति रूपमस्ति क्राम्यति इत्यपि रूपमस्ति बहुशः काव्येषु दृश्यते यावत् प्रतापनिधिराक्रमते न भानु आक्रमते इति अस्ति दुःखेन निश्चक्रमुरश्ववाराः बहु उदाहरणानि सन्ति उपक्रमे पल्लवरागताम्रा इति कुमारसम्भवे अस्ति
अस्तु क्रमुपादविक्षेपे इति धातु क्रमधातु क्रमधातोः इदानीं किञ्चित् एतस्य दीर्घा प्रक्रिया भवति भवन्तः अपि किञ्चित् वदन्ति चेत् सरलतया शीघ्रं गच्छामः वयं तत्र किञ्चित् विशिष्टरूपमस्ति प्रथमं तु अस्माभिः नामधातु सिद्धता करणीया तदनन्तरं पुनः युच् भवति तर्हि कथं भवति प्रथमं तु तत्र किं भवति यङ् प्रत्ययः भवति यङ् प्रत्ययः नामधातु प्रत्ययः भवति यङ् प्रत्ययः भवति नित्यं कौटिल्ये गतौ नित्यं कौटिल्ये गतौ इति एकं सूत्रं तेन सूत्रेण यङ् प्रत्ययः विधीयते यङन्तशब्दाः नामधातवः वयं जानीमः तदहम् इतः पूर्वं धातोरेकाचो हलादेः क्रियासमभिहारे यङ् इति अस्ति तर्हि तत्र एतेन तस्मात् सूत्रात् यङ् इति अनुवर्तते यङन्तरूपाणां विषये विवरणं कर्तुम् इदानीं समयः नास्ति केवलं प्रक्रियां रूपं दर्शयामि यङ् अनन्तरं यङ् लुङन्त सर्वे प्रकरणानि कौमुद्यां भवन्ति क्रमशः एकैकं पठनीयं तत्र यङ् भवति तर्हि अग्रे किं भवति तर्हि अत्र कः प्रत्ययः भवति य यङ् इत्यत्र ङकारः इत् भवति ङकारः इत् भवति तर्हि तत्र केवलं तत्र एतदस्ति यङ् यङ् मध्ये किं भवति यङ् इत्यत्र ङकारः इत्यस्ति इति कृत्वा तदहं ब्राकेट् मध्ये स्थापितवान् ब्राकेट् मध्ये इत्युक्ते यङ् यङ् इति बुद्ध्या कृतवान् ङकारः इत् भवति तर्हि क्रम या इति तिष्ठति क्रम या इति तिष्ठति चेत् तत्र किं भवति तत्र संज्ञः इति सूत्रमस्ति संज्ञः इति सूत्रेण किं भवति तत्र द्वित्वं भवति खलु क्रा म अनन्तरं यङन्तधातु भवति चेत् यङ सन् इत्यादिकं भवति तत्र द्वित्वं भवति तत्र तथा नियमः द्वित्वं भवति धातोः अनन्तरं य अग्रे क्रम क्रम य एतद् लिट् धातोरनभ्यासस्य इव चलति तदनन्तरं पुनः किं भवति अग्रे द्वित्वं भवति हलादिशेषः भवति हलादिशेषः भवति चेत् किं भवति का क्रम य का अरे का अनन्तरं क्रम य इति भवति अग्रे तस्य कुहोश्चुः इति सूत्रेण चुत्वं भवति चेत् किं भवति च च च क्रम या इति भवति राइट च क्रम या इति भवति च क्रम या भवति चेत् तत्र एकं सूत्रमस्ति नुगतो अनुनासिकान्तस्य इति सूत्रमस्ति नुगतो अनुनासिकान्तस्य इति सूत्रेण अनुनासिकान्तस्य अङ्गस्य यः अभ्यासः तस्य अकारान्तस्य नुग आगमः भवति यङ् लुकोः परतः इति सूत्रार्थः स्पष्टः धातु अङ्कः अनुनासिकाङ्कः तस्य अभ्यासः तस्य अकारान्तस्य नुक् इति आगमः भवति अङ्कस्य कदा किं परे यङ् परे अथवा यङ् लुक् परतः इति अस्ति तन्तयते तन्तनीति तन्तन्यते जङ्गम्यते इत्यादि उदाहरणानि तत्र दत्तानि सन्ति रम् यदि तादृशं यदा पश्यतु किं किं भवति अनुनासिकान्तदात् अङ्कं भवति तस्य अभ्यासः तस्य अकारान्तस्य अभ्यासः अकारान्तः भवति तस्य नुमागमः भवति नुक् इति आगमः भवति तर्हि अत्र पश्यतु सर्वम् अस्ति धातु अनुनासिकान्त अस्ति
अभ्यासः अस्ति, अकारान्तः अस्ति, यङ् परे अस्ति। तर्हि अत्र किं भवति? च किं भवति? कः आगमः भवति? नुक् आगमः भवति। क्रमधातु अनन्तरं य इति भवति। तत्र अनुबन्धलोपे च भवति, पुनः न भवति, क्रम अनन्तरं य इति भवति। अग्रे नकारस्य किं भवति? नकारस्य तत्र किं भवति? नष्टपदान्तस्य झलि नश्चापदान्तस्य झलि इति सूत्रेण तत्र किं भवति? नश्चापदान्तस्य झलि इति सूत्रेण एतद् भवति, अनुस्वारः भवति। तर्हि अनुनासिकः तत्र एतद् भवति। तर्हि च अनन्तरं किं भवति? च न भवति खलु? न क्र म या अपि योजयामः तर्हि किं भवति? चङ्क्रम्य इति भवति। चङ्क्रम्य सनाद्यन्तो धातवः, सनाद्यन्ता धातवः इति सूत्रेण तस्य धातुसंज्ञा भवति। इदानीं धातुसंज्ञा करणीया भवति अत्र। अस्य धातु कारण अयं धातुः न, धातुसंज्ञा विधीयते। तर्हि किं भवति? सनाद्यन्तः धातवः इति तत्र किं भवति? तत्र सनाद्यन्ता धातवः इति सूत्रेण धातुसंज्ञा भवति। धातुसंज्ञा भवति चेत् तस्मात् किं भवति? अनेन सूत्रेण युच् प्रत्ययः भवति। जुं चङ्क्रम्य दन्त्रम्य इति सूत्रेण इत्यादि सूत्रेण तत्र युच् प्रत्ययः भवति। चकारस्य लोपः भवति, यु इति भवति। चङ्क्रम्य अन इति भवति। चङ्क्रम्य अन इति भवति। तत्र चङ्क्रम्य इति भवति। तत्र किं भवति इत्युक्ते चङ्क्रम्य इति यकारः अस्ति। तत्र यकारस्य तत्र एकं सूत्रमस्ति। किमस्ति? यस्य हलः इति एकं सूत्रम्। यस्य हलः इति सूत्रम्। यस्य हलः इति तत्र किं भवति? यस्य हलः इति सूत्रेण हलः उत्तरस्य यशब्दस्य आर्धधातुके लोपः भवति इति। आर्धधातुके भवति इति। यस्य हलः इति यङ् यकारस्य लोपः भवति। यङ् यकारस्य लोपः भवति। हल उत्तरस्य तत्र किं भवति? यशब्दस्य आर्धधातुके परे लोपः भवति इति। तत्र यकारस्य लोपः भवति। यकारस्य लोपः भवति चेत् किं भवति? पश्यामः। किञ्चित् पूर्वमेव उक्तवान्, दीर्घ प्रक्रिया अस्ति। चङ्क्र एवं भवति खलु? चङ्क्रम इति भवति। य इत्यस्य लोपः भवति। तस्य उत्तर अकारः तु अस्ति एव, अन इति भवति। चङ्क्रम अन। अतो लोपः इति सूत्रेण अकारस्य लोपः भवति। अतो लोपः इति अकारलोपे तत् सूत्रं स्मरन्ति खलु भवन्तः? इतः पूर्वम् आगतम् इति मन्ये, इति स्मरामि अहम्। अतो एतत् सूत्रम् अतो लोपः इति सूत्रम्। अतो लोपः इति सूत्रेण किं भवति? अकारान्तस्य आर्धधातुके लोपः भवति। अकारान्तस्य आर्धधातुके लोपः भवति। तर्हि अन्तिम अकारस्य लोपः भवति। तर्हि चङ्क्रम इति मकारोत्तर अकारस्य लोपः भवति चेत् चङ्क्रम अन। तर्हि मिलित्वा च क्र म न भवति। नकारस्य णत्वे चङ्क्रमण। चङ्क्रमण इति भवति। नकारस्य णत्वे सङ्क्रमण इति भवति। तदनन्तरं तत्र सुप्रत्ययः, सुप्रत्ययस्य ऋत्वम् अनन्तरं तस्य विसर्गः। तदा किं रूपं भवति? चङ्क्रमणः इति रूपं भवति। चङ्क्रम
न ह इति भवति चङ्क्रमणः इति भवति। चङ्क्रमणः इत्युक्ते अत्र यङन्तशब्दः कस्मिन् अर्थे भवति वारं पौनःपुन्येन यद् भवति तद् दर्शयति पौनःपुन्यतां दर्शयति यङ् प्रत्ययः पौनःपुन्यतां दर्शयति तर्हि यः अत्यन्तं भ्रमणं करोति अथवा पुनः पुनः भ्रमणं करोति इत्यादिषु अर्थेषु यः यः भवति सः सादृशस्वभावः यस्य अस्ति सः चङ्क्रमणः इति भवति। चङ्क्रमणम् इति भवति खलु रक्तचङ्क्रमणम् इति ब्लड सर्कुलेशन् इत्यर्थे चङ्क्रमणम् इति शब्दः भवति कारणं वारं वारं चलति वारं वारं तत्र भ्रमणं भवति इति कृत्वा अथवा तादृशार्थे चङ्क्रमणः इति शब्दः भवति। एवमेवं वारं वारं किञ्चित् कुटिलगतिः भवति यस्य वारं वारं तादृशः पौनःपुन्येन तादृशं करोति सः तादृशः अस्ति दन्द्रमणः इति शब्दः। दन्द्रमणः इति द्रमगतौ इति धातु। कः धातुः द्रमगतौ इति धातु। पश्यतु द्रमति द्रमतः द्रमन्ति द्रमसि द्रमथः द्रमथ द्रमामि द्रमावः द्रमामः इति टु गो इति अहं द्रमामि इत्युक्ते अहं गच्छामि इत्यर्थः। गत्यर्थक इदानीं पर्यन्तं 25 धातवः अस्माभिः दृष्टाः। भवन्तः स्मरन्ति वा इति अहं न जानामि परन्तु आहत्य 25 उपरि धातवः एतावत् पर्यन्तं टु गो गतौ इत्यर्थे वयं दृष्टवन्तः। गत्यर्थक 40 अधिकधातवः सन्ति। 40 अधिकधातवः गत्यर्थकः धातवः यदा केवलं यदा एवं वयं गतौ इति वयं टैप् कुर्मः पश्यतु कति धातवः सन्ति इति भवन्तः पश्यन्तु। एते सर्वे गत्यर्थकधातवः 40 न ततोपि अधिकधातवः सन्ति। पश्यतु सर्वे गत्यर्थकधातवः तत्रापि अधिकतया भुवादिगणे एते सर्वे धातवः यदा वयं कदापि न श्रुतवन्तः तादृश बहवः। पश्यतु अंशः 100 अस्ति। कति धातवः आगताः पश्यन्तु 300 कति 3 पश्यतु तत्र 40 इति अहम् उक्तवान् सामान्यप्रयोगे ये सामान्यतः प्रयोगे भवन्ति 246 धातवः सन्ति अत्र 300 पर्यन्तम् इत्युक्ते भवति 246 धातवः परन्तु किञ्चित् 40 पर्यन्तं लोके प्रचलिताः भवन्ति अन्ये एतादृशाः भवन्ति बहवः धातवः 246 धातवः सन्ति। अस्तु कः धातुः अस्ति इदानीम् अस्माभिः दृष्टधातुः कः द्रम। प्रक्रिया दर्शनीया वा समानमस्ति यदि करणीयं चेत् करिष्यामि अन्यथा शीघ्रं शीघ्रं कुर्मः चिन्ता नास्ति एकवारं यङ् धातूनामपि प्रक्रिया एतेन व्याजेन पठनं भवति चेत् योग्यं केवलं मुद्रणार्थं समयः भवति। द्रम धातु भवन्तः शीघ्रं शीघ्रं वदन्ति अहमपि टैप् कृत्वा गच्छामि। यङ् तदनन्तरं किं भवति द्वित्वं भवति चेत् द्वित्वं भवति चेत् या इति भवति अनन्तरं हलादिशेषः भवति चेत् द्रा द्रम अनन्तरं या अनन्तरं किं भवति दा द्रम यावदेव अस्ति खलु तत्र किं भवति नुकतो अनुनासिकस्य इति सूत्रेण तत्र दा न द्रम अनन्तरं या भवति तस्य पुनः एतत् तत्र किं द
दन्द्रम अनन्तरं मिलित्वा किं भवति? दन्द्रम्य भवति। तदनन्तरं ततः यु, तर्हि दन्द्रम्य अन भवति। यकारस्य यकारोत्तर अकारलोपः, तर्हि दन्द्रम अन अनन्तरं किं भवति? दन्द्रम अतो लोपः इति तत्र लोपः भवति। तर्हि अनन्तरं नकारस्य अर्थं भवति दन्द्रमण इति भवति। तस्मात् सुप्रत्ययः, सुप्रत्ययस्य विसर्गः, तर्हि कृत्ये विसर्गे किं रूपं भवति? दन्द्रमण इति रूपं भवति। दन्द्रमणः। इदानीं भवन्तः सरलतया एतादृशप्रक्रियाः कर्तुं शक्नुवन्ति। अत्यन्तं श्रुत्वा दृष्ट्वा अभ्यासः अपि जायते। तदर्थमेव बुद्ध्या अहं करिष्यामि, अन्यथा अहं स्किप् कर्तुं शक्नोमि। एतावत् पश्यतु इति, परन्तु वारं वारं बुद्ध्या लिखामि, कारणम् अहं जानामि बहवः एतदनन्तरं न पठन्ति। इदानीं यत् स्मरणं भवति तत् स्मरणं भवति, अधिकं पठितुं समयोपि न भवति सर्वेषाम्। अस्तु, नाम अग्रिमधातु। इदानीं सामान्यधातवः। इदानीं नामधातु अभवत् इति कृत्वा अग्रिमधातु कः अस्ति? सृगतौ। सृगतौ इति धातु तत्र भुवादिगणे अस्ति। कथं भवति सिद्धरूपं? सृगतौ यदा सरति, एतदपि दृष्टं, बहुवारं दृष्टम् अस्माभिः। तत्र प्रक्रिया कथं भवति इति प्रक्रिया एकवारं शीघ्रं पश्यामः। एकमेव वदामि, अन्यत् सर्वं समानं। सृ अस्ति, यु अस्ति, अग्रे गुणः। अस्तु, नाम गुणः अपि कृतः मया, अनादेशः अपि कृतः। तर्हि किं भवति? नकारस्य णत्वं, सकारस्य णत्वं सरण इति भवति। तस्मात् सुप्रत्ययः, सुप्रत्यये विसर्गे सरण इति रूपं भवति। शरणः जातः। तरणः इति शब्दः। सृ यु इवोरनागो इति अनादेशः, सार्वधातुकगुणः। तर्हि सृ ऋकारस्य सर अन, तत्र पुनः सरण इति भवति। नकारस्य णत्वं सरण इति। अग्रे तावदेव दत्तमस्ति। अन्य उदाहरणानि दत्तानि न सन्ति। तत्र किं किम् अस्ति, तत्र के धातवः भवन्ति तद् भवन्तः द्रष्टुं शक्नुवन्ति, स्वयमेव कर्तुं शक्नुवन्ति। यदा गृधधातु अस्ति, गृधन, ज्वलधातु अस्ति चेत् ज्वलनः, शोचनः इत्यादि तत्र उदाहरणानि द्रष्टव्यानि। एतानि त्रीणि उदाहरणानि दत्त्वा आचार्यः अग्रे गच्छति। एकवारं पश्यामः, विवरणमस्ति किञ्चित्। एवमेवं रूपाणि तत्र दत्तानि सन्ति, भवन्तः द्रष्टुं शक्नुवन्ति। एतानि रूपाणि भवन्तः स्वयं करणीयानि। गर्दनः, ज्वलनः, शोचनः, लशनः, पतनः, पदनः इत्यादि तत्र दत्तानि सन्ति। तर्हि अत्र एकः प्रश्नः अस्ति। पूर्वेण सिद्धे पदिग्रहणं लशपत इति उकन्याबाधा मा भूदिति इति अस्ति। तत्र प्रश्नः, तत्र किमस्ति? पूर्वेण सिद्धे अनुदात्तेतश्च हलातेः इति पूर्वसूत्रम्। अनुदात्तेतश्च हलातेः इति पूर्वसूत्रम्। तेन पूर्वसूत्रेण तत्र पदग्रहणं, पद इति तत्र भवति।
पदधातोः युच् भवति कारणं पदधातु अस्ति अनुदात्त इत् अस्ति हलादि अस्ति अकर्मक धातु अस्ति तर्हि पूर्वसूत्रेण नाम केन सूत्रेण अनुदात्तेदश्च हलादेः इति सूत्रेण तस्य किं प्राप्नोति युच् प्रत्ययः भवति तर्हि तेन सूत्रेण युच् प्रत्यये प्राप्ते अस्मिन् सूत्रे पुनः युच् प्रत्यय निमित्तं पदग्रहणं किमर्थम् इति प्रश्नः अनुदात्तेदश्च हलादेः इति सूत्रम् पदशब्दः पद इति धातु हलादि अस्ति अनुदात्त इत् अस्ति अकर्मकः अस्ति तर्हि पुनः तत्र युच् प्राप्ते सति पुनर्ग्रहणं किमर्थम् इति प्रश्नः तदेव पूर्वेण सिद्धे पदग्रहणं पश्यतु अत्र पूर्वेण सिद्धे पदग्रहणं लशपत इति उगञा बाधा मा भूदिति तत्र एक इतोपि अपवादसूत्रमस्ति लशपत पद इत्यादिषु स्थानेषु एवं भवति एक पदधातोः उकञ् इति एकः प्रत्ययः विधीयते अग्रे सः प्रत्ययः अपवादप्रत्ययः कस्य अपवादप्रत्ययः युच् इत्यस्य अपवादप्रत्ययः तर्हि किमस्ति कः नियमः अस्ति पदग्रहणं द्विवारं क्रियते अत्र लशपत इति सूत्रे अपि गृह्यते पूर्वसूत्रेणापि प्राप्ते पूर्वसूत्रेण अनुदात्तेदश्च हलादेः इति सूत्रेण पद इति धातोः युच् प्राप्ते पुनः ग्रहणं ज्ञापकमस्ति किं ज्ञापकमस्ति अग्रे उकञ् इति तत्र उगञा बाधा मा भूत् इति उकञा बाधा मा भूत् इति अर्थात् उभयमपि भवेत् किमर्थमिति तत्र वासरूपविधिः तच्छीलकेषु नास्ति एतदहं बहुदिनेभ्यः प्रतिदिनम् एतद् वदामि वासरूपो अस्त्रियाम् इति उत्सर्गः अपवादस्य विकल्पेन बाधा बाधते इति अपवादः उत्सर्गस्य विकल्पेन बाधते इति तत्र नियमः कुत्र नास्ति तच्छीलकेषु नास्ति तत्र नित्यबाधा भवति तर्हि पदग्रहणं यदि अत्र न क्रियते तर्हि किं भवति तत्र उकञ् इति लशपतपद इति सूत्रेण उकञ् प्रत्ययेन युच् प्रत्ययस्य नित्यबाधा भवति नित्यबाधा भवति चेत् तत्र किं भवति तत्र तादृशं रूपं न भवति कीदृशरूपसिद्धिः न भवति नित्यबाधा भवति चेत् किं रूपं न भवति तत्र एतद् रूपं न भवति किं रूपं न भवति तत्र पदनः इति रूपं न भवति पादुक इति रूपं भवति पादुक इति रूपं भवति उकञ् प्रत्ययः भवति चेत् पादुक इति रूपं भवति पादुक इति रूपसिद्धिः भवति पदनः इति रूपं न भवति परन्तु पदन इति रूपं प्रयोगे अस्ति तस्य रूपस्य प्राप्तिः अपेक्षिता अस्ति तेन कारणेन तत्र भवन्तः जानन्तु वासरूपविधि कुत्र नास्ति तच्छीलकेषु अर्थेषु नास्ति तत्र नित्यबाधा भवति उत्सर्गस्य अपवादेन नित्याबाधा भवति परन्तु एष नियमः अपि प्रायिकः नियमः सर्वत्र नित्यबाधा न भवति तर्हि अत्र विषयत्रयमस्ति वासरूपविधि धातोः अधिकारे अपवादप्रत्ययाः नित्यम् उत्सर्गं बाधन्ते इति एकविधि तस्य अपवादः अस्ति तस्य विधेः अपवादः अस्ति तच्छीलकेषु अर्थेषु उत्सर्गस्य अपवादेन नित्यबाधा भवति इति द्वितीयः विषयः तृतीयः विषयः अस्ति सोऽपि नियमः प्रायिकः नियमः इत्युक्ते अनित्यविधिः अस्ति अर्थात् प्रायेण भवति कुत्रचित् न भवति इत्यपि अस्ति एतत् पायिण्ट् त्रयं 1 2 3 वासरूपो अस्त्रिया तच्छीलकेषु अर्थेषु किं नास्ति तच्छीलकेषु परस्परं वासुरूपविधिः नास्ति परन्तु तत्रापि पुनः अस्ति सः नियमः प्रायिकः प्रायेण विधिः अस्ति प्रायिकनियमः इति तद् भवन्तः
एतत्त्रयं सर्वदा स्मर्तव्यम् इति अवश्यं प्रायिकं च एतत् ज्ञातव्यम् इति भवति इति तदर्थमेव अत्र पादग्रहणं पदधातोः ग्रहणं कृतम् इति तत्र एवम् उक्तम् पूर्वेण सिद्धे पदग्रहणं लषपतपद इति उकन्या बाधामाभूत् बाधा इत्युक्ते अत्र नित्यबाधा बाधामाभूत् इत्युक्ते नित्यबाधा वैकल्पिकबाधा तु नास्ति नित्यबाधा तु मा भवेत् तेन किं ज्ञातव्यम् एतेन ज्ञापकेन ताच्छीलकेषु परस्परं वासरूपविधिः नास्ति इति तेन अलङ्कृञः तृन् एतत् अस्माभिः पूर्वं दृष्टमस्ति तेन अलङ्कृञः अलम् उपसर्गपूर्वः कृञ्धातोः तत्र तृन् प्रत्ययः न भवति इष्णुच् प्रत्ययः भवति खलु अलङ्करिष्णुः इति रूपं भवति तृन् न भवति अलङ्कर्ता इति रूपं न भवति तृन् न भवति तत्र तृन् न भवति अन्यथा इष्णुच् अनन्तरं तृन् स्वरूपं नास्ति तृन्निति सामान्यम् अनन्तरम् इष्णुच् इति अपवादः तर्हि तृन्नपि भवितुम् अर्हति इष्णुच् अपि भवितुम् अर्हति अलङ्करिष्णुः इति भवति इति तत्र अलङ्करिष्णुः इति भवितुम् अर्हति अलङ्कर्ता इत्यपि भवितुम् अर्हति तथा नास्ति तृन् इति एषः विषयः तावदेव तत्र ज्ञातम् इति मन्ये न ज्ञातं चेत् कालान्तरे ज्ञास्यति क्रुधमण्डार्थेभ्यश्च इति अग्रिमं सूत्रम् क्रुधमण्डार्थेभ्यश्च किमस्ति सूत्रार्थः स्पष्टः कः सूत्रार्थः स्यात् क्रुधधातु कृतार्थाः धातवः तदनन्तरं किं मण्डार्थाः धातवः क्रुधश्च मण्डश्च क्रुधमण्डौ तौ अर्थौ येषां ते क्रुधश्च मण्डश्च क्रुधमण्डौ तौ अर्थौ येषां ते कृतमण्डार्थाः तेभ्यः इति पञ्चमी बहुवचनं तेभ्यः च इति चकारग्रहणेन युच् प्रत्ययविधायकं सूत्रं युच् भवति तत्र किं किं केभ्यः धातुभ्यः क्रुधार्थेभ्यः धातुभ्यः मण्डार्थेभ्यः धातुभ्यः राइट तर्हि क्रुध कोपे क्रुधार्थ नाम कोपार्थक धातु मणिभूषायाम् इत्येतदर्थेभ्यः च धातुभ्यः युच् प्रत्ययः भवति इति यः क्रोधः सर्वदा स्वभावः अस्ति क्रोधनः इति भवति क्रुध धातोः अर्थे रुष धातु तर्हि रोषणः यः भूषणं करोति सर्वदा अलङ्कारादिकं करोति मेकअप करोति ब्यूटी पार्लर गच्छति सः मण्डनः भूषणः इत्यादि प्रयोगः भवति तेषां कृते भूषणः इति तत्र एतदस्ति क्रोधनः रोषणः मण्डनः भूषणः इत्यादि शब्दाः तत्र अस्ति तर्हि क्रुध क्रोधे इति धातु वयं जानीमः तर्हि तस्मात् किं भवति साक्षात् प्रक्रियां पश्यामः एतस्य आवश्यकता नास्ति कः धातुः क्रुध धातोः यु धातोः स्थाने किं भवति अन अनन्तरं किं भवति क्रुध धातोः उकारस्य किं भवति लघुपथगुणः तर्हि किं भवति क्रोध इति भवति अनन्तरं क्रोध अन तर्हि किं भवति मिलित्वा क्रोधन इति भवति तस्मात् सुप्रत्ययः तदनन्तरं तस्य ऋत्वं तस्य विसर्गः तर्हि किं रूपं क्रोधनः इति रूपं भवति स्पष्टम् अभवत् खलु एवं लिखित्वा दर्शयति चेदपि अवगन्तुं शक्यते न कापि समस्या नास्ति यु इत्यस्य स्थाने अन आदेशः
पुनः गुणः क्रोध अन क्रोधन सु एवमेव अन्य उदाहरणानि द्रष्टव्यानि अन्यत् किमस्ति रोषणः रोषणः तस्मिन्नेव तत्र कः धातुः अस्ति रुष रुषे रुष रुष हिंसायाम् इति धातुः भवति खलु रुष रोषे रुष रोषे इति अस्ति चुरादि रोषयति इति रुष रोषे इति धातु क्रोधार्थकधातुः अस्ति तस्मादपि एवमेवं भवति रुष धातु रुष इति धातुः भवति एवमेव समानप्रक्रिया भवति अन्य सर्वं समानं रुष यु रुष अन गुणे रोष अन रोषण नकारस्य णत्वे रोषण सुप्रत्ययरुत्ते विसर्गे रोषणः इति रूपं भवति मडि मडि धातु मडि भूषायां मडि भूषायां मडि इति अस्य मुद्रणे समयः भवति मडि मडिभूषायाम् इति धातुः अस्ति मडिभूषायाम् इति तत्र पश्यतु मडिभूषायाम् इतितो नुं धातोः इति नुमागमः भवति मण्ड इति भवति यत्र यत्र धातोः यत् नास्ति इदितो नुं धातोः इति इदित् अस्ति खलु धातु नुमागमः भवति तेन किं भवति मण्ड इति भवति मण्ड अर्थात् यः नकारः दृश्यते वस्तुतः सः नकारः नुमागमः अस्ति तस्य णत्वं भवति तत्र नकारस्य णत्वे मण्ड इति अनुस्वारस्य परसवर्णः मण्ड इति भवति नश्चापदान्तस्य चलीति तदनन्तरं मण्ड इति भवति अग्रे ततः मण्ड इति अस्मात् किं भवति मा तत्र मुद्रणं कष्टं भवति किञ्चित् नकारस्य एकक्षणं मा ण अनन्तरं कः डकारः मण्ड इति धातु पश्यतु यु इति भवति मण्ड यु इति भवति चेत् मण्ड पुनः किं भवति अन अनन्तरं किं भवति मिलित्वा मण्डन मण्डन इति भवति तस्मात् सुप्रत्ययः ऋते विसर्गे किं भवति मण्डनः इति भवति मण्डनः इति एवमेवम् अग्रिमधातुः अस्ति भूषधातु भूषणार्थकधातु भूष इति धातु तस्मात् भूषणः इति भवति भूष इति धातु अलङ्कारे इति भूषणः इति अस्ति कथमस्ति भूषति भूषतः भूषति इति भूषति इति भूषधातु यदा वयं जानीमः केयूराणि न भूषयन्ति पुरुषं हारानचन्द्रोज्ज्वला इति रैट् एतावदेव अस्ति एवमस्ति मध्याह्ने 3 मम एकः वर्गः अस्ति इच्छन्ति ते आगन्तुं शक्नुवन्ति तत्र तत्र स्त्रीप्रत्ययविषये 3 अस्ति तस्य लिङ्क् एकैव लिङ्क् अस्ति तत् कृदन्तप्रकरणे अहं पूर्वं स्थापितवान् अस्तु वयम् इदानीम् अत्र तिष्ठामः शान्तिमन्त्रेण कुर्मः सर्वे भवन्तु सुखिनः सर्वे सन्तु निरामयाः सर्वे भद्राणि पश्यन्तु मा कश्चित् दुःखभाग् भवेत् ॐ शान्ति शान्ति शान्तिः